हवेवं शिववन्ते एतावन्तो वै देवानागुं समाः तदेवास्मै सवान् प्रेष्यन्ते अयेनं पुनस्तु वन्दे राज्याय देवसु राजा भवति वीराजनं दर्शयामि रक्षां धारयामि इदं विष्णुर्वचक्रमे त्रयधारुतदेवतो समूढवस्य बाहुंसरे विष्णोरगाढमति विष्णोश्च पृष्ठमसि विष्णोधनप्तैश्चो विष्णोश्चोरस विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीमहाविष्णुदेवताभ्यो नमः दिव्यमङ्गलोत्तरानन्दकर्पूर धृतभक्तिवीराजनं दर्शयामि रक्षां धारयामि श्रीराष्ट्रियाय श्री अम्बयोदृभ्यो दधाति श्री अशकृत्यं सन्दत्यै सन्धीयते प्रजया पशुभिर्य य एवं वेद।